ततो रावणनीतायाः सीतायाः शत्रुकर्षणः एष पदमन्वेष्टुं चरणाचरितेपथी ॐ हरिमर्कटमर्कटाय नमः यस्य त्वेतानि चत्वारि वा धातव स्मृतिर्मतिर्धृतिर्ताक्षं सकर्मसु सकर्म सीदति ॐ हरिमर्कटमर्कटाय नमः अनिर्वेदः श्रियोमूलम् अनिर्वेदः परमं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः ॐ हरिमर्कटमर्कटाय नमः नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्मै जनकात्मजायै नमोस्तु रुद्रेन्द्रमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः ॐ हरिमर्कटमर्कटाय नमः प्रियान्न सम्भवे दुःखम् अप्रियादधिकं भयं ताभ्यं हि मे वियज्यन्ते नमस्ते शा महात्मनाम् ॐ हरिमर्कटमर्कटाय नमः रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे ॐ हरिमर्कटमर्कटाय नमः जयाति बलो रामो लक्ष्मणच्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः ॐ हरिमर्कटमर्कटाय नमः यज्ञस्य पतिश्रुश्रूषा यज्ञस्य चरितं तपः यदि वा त्वं सीतो भव हनुमन्तः ॐ हरिमर्कटमर्कटाय नमः तं त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्षसि राघवम् हरिमर्कटमर्कटाय नमः